नमस्काराः बन्धवः। मासाधिकावधि व्यवधानानन्तरं तैस्तैर्हेतुभिः वयं पुनरद्य कौमुद्याः तिङन्तप्रकरणपाठे सङ्गताः स्मः। यथा स्मरन्ति भवन्तः विगते 53तमे पाठे भ्वादिप्रकरणस्य कुथि पुथि लुथि मथि इत्येतेषां धातूनां सर्वेषु लकारेषु कर्तृवाच्ये रूपाणि अस्माभिः श्रुतानि। तदनन्तरम् अद्य अग्रे आरभ्यते। अग्रिमो धातुः वर्तते षिध गत्याम्। गतौ अर्थे अयं धातुरस्ति। षिध इति शोपदेशः अस्ति। शोपदेश लक्षणम् अत्र घटते। किन्तावत् शोपदेश लक्षणं स्मरन्ति? शोपदेश लक्षणं स्मरन्ति भवन्तः? किमस्ति शोपदेश लक्षणं? दन्त्याजन्तशादयः एकाचः शोपदेशः। तत्र अव्याप्ति अतिव्याप्ति परिहाराय केषाञ्चित् परिगणनं केषाञ्चित् निषेधः अस्ति। लक्षणं तु एतावदेव अस्ति। दन्त्याजन्तशादयः शोपदेशाः एकाचः शोपदेशाः स्युः। षिध अत्र सकारात् परः अच् इकारः वर्तते। अतः अजन्त सकारः अजन्तः अर्थात् अच् परः यस्मात् तादृशः सकारः अस्ति तदादित्वात् अयं धातुः शोपदेशः। अतः धात्वादेः शः सः इति सूत्रेण मूर्धन्यस्य आदेः षकारस्य स्थाने दन्त्यः सकारः आदेशो भवति। आदेशे कृते षिध इति धकारान्तः धातुरस्ति। तस्मात् धातोः लटि प्रथम पुरुषैकवचने तिपि कर्तरि शप् इति शपि षिध इत्यस्य लघुपधत्वात् उगन्त लघुपधस्य च इति गुणे इकारस्य एकारे सम्मेलने सेधति इति रूपम्। एवं च लटि रूपाणि भवन्ति सेधति सेधतः सेधन्ति सेधसि सेधथः सेधथ सेधामि सेधावः सेधामः। लिटि लकारे सिद्ध धातोः लिटि प्रथम पुरुषैकवचने तिवादेशे तिपः स्थाने णलादेशे सिद्ध अ इत्यत्र धातोर् द्वित्वे सिद्ध सिद्ध अ पूर्वस्य अभ्यास संज्ञायां तत्र हलादिशेषे धकार लोपे सि सिद्ध अ णलि परे उगन्त लघुपधस्य च इति उपधायाः गुणे सि सेध अ सम्मेलने सि सेध। अत्र अभ्यासे सि इति इकारः वर्तते इण्। तस्मात् परः उत्तरखण्डे सेध इत्यत्र यः सकारः सः आदेशरूपः अस्ति। मूर्धन्यस्य स्थाने दन्त्यः आदेशः। तस्य आदेशरूपसकारस्य आदेशप्रत्यययोः इति सूत्रेण मूर्धन्यादेशो भवति। अतः रूपं भवति सिषेध। द्विवचने बहुवचने च प्रथम पुरुषे लिटः कित्वात् असंयोगाल् लिट् कित् इति सूत्रेण उगन्त लघुपथस्य च इति प्राप्तस्य गुणस्य किङ् इति च इति निषेधो भवति। अतः गुणाभावे रूपं भवति। द्विवचने सी धातुः बहुवचने
शिशीधुः। मध्यम पुरुषैक वचने शिपः स्थाने थलादेशे तस्य वलाद्यार्धातुकत्वात् इडागमे उपधा गुणे शिषेधिथ इति रूपम्। द्विवचने शिशिधातुः, बहुवचने शिशिधा, उत्तम पुरुषैक वचने नलि गुणे शिषेधा, द्विवचने गुणाभावे शिशिधिव, बहुवचने शिशिधिमा। एवं च लिटि रूपाणि सन्ति शिषेधा, शिशिधातुः, शिशिधुः, शिषेधिथ, शिशिधातुः, शिशिधा, शिषेधा, शिशिधिव, शिशिधिमा। लुटि लकारे प्रथम पुरुषैक वचने तिवादेशे सिद्धति शपं बाधित्वा तासि प्रत्ययो भवति। सिद्धतास् ति तिपः स्थाने डा आदेशो भवति। डा प्रत्ययस्य दित्वात् अवस्यापि तास् इत्यस्य टेः आसः लोपो भवति। ताशः बलाद्यार्धातुकत्वात् इडागमो भवति। सिद्ध इत्यस्य उपधा गुणो भवति। सेध इ ता सम्मेलने सेधिता इति रूपम्। एवं च लुटि लकारे रूपाणि भवन्ति सेधिता, सेधितारौ, सेधितारः, सेधितासि, सेधितास्थः, सेधितास्थ, सेधितास्मि, सेधितास्वः, सेधितास्मः। एवमेव लृटि सिद्ध धातोः लृटि प्रथम पुरुषैक वचने तिवादेशे सिद्धति शपं बाधित्वा स्य विकरणे तस्य बलाद्यार्धातुकत्वात् इडागमे धातोः उपधा गुणे स्य इति प्रत्ययावयवस्य सकारस्य इणः परत्वात् आदेश प्रत्यययोः इति सूत्रेण मूर्धन्यादेशे सेधिष्यति इति रूपम्। त्रिटि रूपाणि सन्ति सेधिष्यति, सेधिष्यतः, सेधिष्यन्ति, सेधिष्यसि, सेधिष्यथः, सेधिष्यथ, सेधिष्यामि, सेधिष्यावः, सेधिष्यामः। अग्रे लोटि यथा लटि तद्वदेव लोट कार्याणि सन्ति विशेषतः एरुः इति इकारस्य स्थाने उकारादेशः शेर्ह्यपि च इति शेर् स्थाने इहि आदेशः तस्य अतो हे इति लोक उत्तम पुरुषे आडुत्तमस्य पिच्च इति आडागमः। मेर्निः इत्यनेन मेह स्थाने निहि आदेशः। तर्हि लोटि रूपाणि सन्ति सेधतु, सेधतात्, सेधतां, सेधन्तु, सेध, सेधतात्, सेधतं, सेधत, सेधानि, सेधाव, सेधाम। लङि अडागमः विशेषः। अन्यानि कार्याणि लड्वदेव लङ् प्रयुक्तानि कार्याणि विशिष्टानि सन्ति इतश्च इति इकारलोपः तस्थस्थमिपां तान्तं ताम इति तसः स्थाने तामादेशः, थसः स्थाने तमादेशः, थस्य स्थाने तादेशः, मिपः स्थाने अमादेशः। अन्यानि कार्याणि लड्वदेव भवन्ति। तर्हि लङि रूपाणि सन्ति असेधत्, असेधताम्, असेधन्, असेधः, असेधतम्, असेधत, असेधानि, असेधाव, असेधाम। एवं विधिलिङि सेधेत्, सेधेताम्, सेधेयुः, सेधेः, सेधेतम्, सेधेत, सेधेयम्, सेधेव, सेधेम। आशीर्लिङि सिद्ध्यात्, सिद्ध्यास्ताम्, सिद्ध्यासुः, सिद्ध्याः, सिद्ध्यास्तम्, सिद्ध्यास्त, सिद्ध्यासम्, सिद्ध्यास्व, सिद्ध्यास्म। लुङि प्रथम पुरुषैक वचने तिपि शपं बाधित्वा चिलौ, चिले स्थाने सिजादेशे तस्य बलाद्यार्धातुकत्वात् इडागमे धातोः उपधायाः गुणे ते इकारस्य इतश्च इति लोपे अप्रिक्तस्य तकारस्य ईडागमे इट इति इति सकार लोपे वर्ण सम्मेलने असेधीत् इति रूपम्। असेधीत्, असेधिष्टाम्, असेधिषुः,
असेधि असेधिष्टम असेधिष्ट असेधिषम असेधिष्व असेधिष्मा। यत्र यत्र सिचः सकारः श्रूयते तत्र तत्र तस्य इणः परत्वात् षत्वं भवति। असेधिष्टाम इत्यादि। लृङि असेधिष्यत् असेधिष्यताम् असेधिष्यन् असेधिष्यः असेधिष्यतम् असेधिष्यत असेधिष्यम् असेधिष्याव असेधिष्याम। एवं च गत्यर्थकस्य सिद्धधातोः सर्वेषु लकारेषु रूपाणि कर्तृवाच्ये उक्तानि। अग्रे षत्व विधानार्थं सूत्रम् उपतिष्ठते। तत् सूत्रमस्ति सूत्रात् प्राक् पंक्तिरस्ति सात् पदाद्योः इति निषेधे प्राप्ते। सूत्रस्य उदाहरणम् अग्रे दत्तमस्ति। परिनिबिभ्यः इति सूत्रान्ते निषेधति। लटि रूपम् अस्ति सेधति, तत्र नि इत्युपसर्गयोगे निषेधति। अत्र सेधति सकारस्य षत्वं विधातव्यम्। तत्सत्वम् आदेशप्रत्यययोः इति सूत्रेणापि प्राप्तम्। यतो हि इण वर्तते नि इत्यत्र इकारः, तस्मात् परः आदेशरूपः सकारः अस्ति। छेदति इति सकारः, तस्य सकारस्य स्थाने मूर्धन्यादेशः आदेशप्रत्ययो इति सूत्रेण प्राप्तः, किन्तु तस्य निषेधो भवति सात् पदाद्योः इति सूत्रेण। तस्य सूत्रस्य अर्थः अस्ति सातेः प्रत्ययस्य अवयवः यः सकारः तस्य षत्वं न भवति, किंच पदादिः यः सकारः पदस्य आदिः पदादिः, तत्र पदात् परस्य आदिः इत्यपि व्याख्या वर्तते। मुख्यः अस्ति पदस्य आदिः पदादिः, तस्य पदादेः सकारस्य षत्वं न भवति। सात् पदाद्योः इति षत्व निषेधकं सूत्रं वर्तते। तस्सेधति इति पदम् अस्ति, तस्य पदस्य आदिः सकारः वर्तते, तस्य सकारस्य पदादित्वात् सात् पदाद्योः इति सूत्रेण षत्व निषेधः प्राप्तः। अतः अत्र षत्वं कथं भवेत्, तदर्थं सूत्रं सूत्रितं, तत् सूत्रम् उपस्थाप्यते। सूत्रमस्ति उपसर्गात् सुनोति सुवति स्यति स्तौति स्तोभति स्था सेनय सेध सिच संज स्वंजाम्। महत्यपि सूत्रे पदद्वयम् एव वर्तते। सूत्रे पदद्वयम् अस्ति। एकम् उपसर्गात् इति पंचम्यन्तम्, अपरं सुनोति इत्यारभ्य स्वंजाम् इत्यन्तम् षष्ठी बहुवचनान्तम् एकं पदम् अस्ति। तत्र इतरेतर योग द्वन्द्वः समासो वर्तते। केषां सुनोतिश्च सुवतिश्च स्यतिश्च स्तौतिश्च स्तोभतिश्च स्थाश्च सेनयश्च शेधश्च सिचश्च संजश्च स्वंजच। स्वंजश्च इति न वक्तव्यम्, स्वंजां वर्तते स्वंज च। स्वंज इत्यस्य प्रथमैकवचने स्वंक इति भविष्यति, श्वंक च इति। तेषां इतरेतर योग द्वन्द्वः इतरेतर योग द्वन्द्वः समासः वर्तते। समस्तं पदं भवति सुनोति सुवति स्यति स्तौति स्तोभति स्था सेनय सेध सिच संज स्वंजः।
तेषां बहुवचने। तो ये अत्र सूत्रे परिगणिताः सन्ति। तेषाम् आदिः यः सकारः तस्य सकारस्य मूर्धन्यादेशो भवति, षत्वं भवति उपसर्गात् परत्वे सति। यदि एते धातवः परे सन्ति तस्मात् उपसर्गात्। उपसर्गेष्वपि यत्र षत्व निमित्तम इण वर्तते तस्मात् उपसर्गात्। यतो हि अत्र उपसर्ग पदम उपसर्गस्थे लाक्षणिकं वर्तते। उपसर्गः अर्थात उपसर्गस्थम किम निमित्तम। निमित्तम किम अस्ति? षत्वस्य इण च कुश्च। परन्तु उपसर्गेषु कुः नास्ति कुत्रापि। अतः असंभवतया तस्य ग्रहणं न कर्तव्यम्, इणः ग्रहणं कर्तव्यम्। यतो हि इणः सन्ति, बहुषु उपसर्गेषु इण वर्तते। अनु, निस्, निर, दोष, दूर, वि, नि, अधि, अपि, अति, सु, अभि, प्रति, परि एतेषु उपसर्गेषु इण वर्तते। अतः उपसर्गात् इत्यस्य अर्थो भवति उपसर्गस्थात् निमित्तात्। परेषां सुनोत्यादीनां यः सकारः तस्य सकारस्य मूर्धन्यः भवति। अपदान्तस्य मूर्धन्यः इति सूत्रात् मूर्धन्यः इति पदम् अनुवर्तते। मूर्धन्यः आदेशो भवति। स च मूर्धन्यः आदेशः कः भवति सकारस्य स्थाने इति तु जानन्ति एव भवन्तः। मूर्धन्यास्तु बहवः सन्ति। के सन्ति मूर्धन्याः? ऋटु रषाणां मूर्धा। मूर्धा स्थानं येषां ते मूर्धन्याः। ऋडिकारः टवर्गः टठ डठ ण रेफः षकारश्च एते मूर्धन्याः वर्णाः सन्ति। मूर्धन्यः इति आदेशे कृते विहिते विधीयमाने वा सकारस्य स्थाने के स्युः मूर्धन्याः? मूर्धन्येषु कथमः मूर्धन्यः स्यात्? जानन्ति भवन्तः। यदि एकस्य स्थाने अनेकेषु आदेशेषु प्राप्तेषु किं क्रियते? अन्यतम निर्धारणाय आन्तरतम्य परीक्षा विधीयते। स्थानेन्तरतमः प्रसंगे सति सदृशतम आदेशो भवति। स्थानीयः सकारः तस्य सकारस्य यः अन्तरतमः मूर्धन्यः स्यात् स आदेशो भविष्यति। अन्तरतम्यं च गृह्यते स्थानतः अर्थतः प्रमाणतः गुणतश्च। तत्र स्थानकृतम् आन्तर्यं तु अत्र भवितुम् एव नार्हति। यतो हि स्थानी अस्ति सकारः, स अस्ति दन्त्यः, तस्य स्थानम् अस्ति दन्ताः। आदेशाः ये प्राप्ताः सन्ति ते सर्वे मूर्धन्याः प्राप्ताः सन्ति। अतः स्थानिनः आदेशस्य च स्थानकृतम् आन्तर्यं तु कल्पयितुम् एव न शक्यते। तर्हि अर्थकृतम् आन्तर्यं स्यात्। तो अर्थस्तु वर्णमात्रस्य न भवति। प्रत्येकं वर्णाः अनर्थकाः भवन्ति। सकारः इत्यस्य स्थानिनः अपि कोऽपि अर्थः नास्ति। सुनोति इत्यत्र सकारस्य कः अर्थः? कोऽपि अर्थः नास्ति। एवमेव ये आदेशाः प्राप्ताः वर्णरूपाः तेषाम् अपि अर्थो नास्ति। अतः अर्थकृतम् अपि आन्तर्यं न संभवति। प्रमाणकृतं प्रमाणकृत आन्तर्ये ग्रहीतव्ये किं भविष्यति? प्रमाणं मात्रा। मात्रा अस्ति स्थानिनः सकारस्य अर्धमात्रा। तो सा अर्धमात्रा सर्वेषां व्यञ्जनानां टवर्गस्य रेफस्य षकारस्य च सर्वेषां
समानम् अस्ति। अतः तेनापि स्थान अन्यतम निर्धारणं भवितुं नार्हति। तर्हि अवशिष्यते गुणः। गुणशब्देन आभ्यन्तर प्रयत्नः बाह्य प्रयत्नश्च उभौ प्रयत्नौ गृह्यते। अत्र यदि आभ्यन्तर प्रयत्न रूपम आंतर्यं गृह्यते तर्हि स्थानिनः सकारस्य आभ्यन्तर प्रयत्नः कः अस्ति स्मरन्ति? सकारस्य आभ्यन्तर प्रयत्नः कः? ईषद् विवृतम् ऊष्मणां स्वराणां च सिद्धांत कौमुद्यां प्रयत्न भेदेन लघु कौमुद्याम् उक्तम् ईषद् विवृतम् ऊष्मणां विवृतं स्वराणां। ईषद् विवृतम् ऊष्मणां स्वराणां च इत्युक्त्या सकारः वर्तते शर्, अतः तस्य आभ्यन्तर प्रयत्नः अस्ति ईषद् विवृतम् इत्याख्यः। सः प्रयत्नः प्राप्तेषु आदेशेषु कस्य वर्तते? ऋडिकारस्यापि वर्तते षकारस्यापि वर्तते। अतः आभ्यन्तर प्रयत्न साम्येन तौ उभौ आदेशौ प्राप्तौ। ईषद् विवृतं यथा ऊष्मणां प्रयत्नः तथैव स्वराणाम् अपि प्रयत्नः। स्वरः अस्ति ऋडिकारः, अतः प्रयत्न साम्यात् ऋडिकारोऽपि आदेशः प्राप्तो भविष्यति। षकारस्तु आदेशः प्राप्तः अस्ति एव। तर्हि केवलेन आभ्यन्तर प्रयत्न साम्येन अन्यतम निर्धारणं कर्तुं न पार्यते। अतः बाह्य प्रयत्नतोऽपि आन्तर्यं ग्राह्यम्। अवगम्यते? आभ्यन्तर प्रयत्नतः अपि बाह्य प्रयत्नतः अपि आन्तर्यम् अत्र ग्राह्यम्। यतोहि केवलेन आभ्यन्तर प्रयत्न कृतान्तरतम्य ग्रहणेन ऋडिकारस्यापि प्राप्तिरस्ति। तन्निवारणाय बाह्य प्रयत्न कृतम् अपि आन्तरतम्यं स्वीकरणीयम्। बाह्य प्रयत्नाः के सन्ति? स्थानिनः सकारस्य के बाह्याः प्रयत्नाः सन्ति? स्मरन्तु। सकारस्य बाह्याः प्रयत्नाः के सन्ति? न स्मर्यते? हसः संबारा नादा घोषाश्च खरो विवाराः श्वासा अघोषाश्च वर्गाणां प्रथम तृतीय पंचमाः यणश्च अल्प प्राणाः वर्गाणां द्वितीय चतुर्थौ शालश्च महाप्राणाः। खर मध्ये खर शब्देन गृह्यते एवं सकारः स्थानी। अतः के प्रयत्नाः सन्ति? विवारः श्वासः अघोषः। शल मध्ये अस्ति, अतः महाप्राणः। विवार श्वासा घोष महाप्राणाः एते प्रयत्नाः सन्ति। कस्य? स्थानिनः सकारस्य। ते एते सर्वे प्रयत्नाः मूर्धन्येषु कस्य वर्णस्य विद्यन्ते? षकारस्यापि विद्यन्ते, सोऽपि शल अस्ति। अतः महाप्राणः अस्ति, किंच सोऽपि खर वर्तते, अतः विवारः श्वासः अघोषः अपि वर्तते। परंतु यथा विवार श्वासा घोष महाप्राणाः एते प्रयत्नाः षकारस्य वर्तन्ते, तथैव एते सर्वे प्रयत्नाः टवर्ग द्वितीयस्य ठकारस्यापि वर्तन्ते। ठकारः अपि खर वर्तते। वर्ग प्रथमाः वर्ग द्वितीयाः शरश्च भवन्ति खर प्रत्याहार वाच्याः। तर्हि यदि केवलं बाह्य प्रयत्न कृतम् आन्तरतम्यम् एव गृह्येत तदा किं स्यात्? सकारस्य स्थाने
ठकारः अपि मूर्धन्यादेशः प्राप्येत तन्निवारणार्थम् आभ्यन्तरकृत अंतरतम्यम अपि ग्राह्यम्। यदि केवलम आभ्यंतर प्रयत्न कृतम अंतरतम्यम गृह्यते तदा ऋडिकारः प्राप्नोति। यदि केवलम बाह्य प्रयत्न कृतम अंतरतम्यम गृह्यते, यदि केवलम आभ्यंतर प्रयत्न कृतम अंतरतम्यम गृह्यते तदा किं भवति? सकारस्य स्थाने ऋडिकारः आदेशः प्राप्नोति। यदा तु बाह्य प्रयत्न कृतम एव अंतरतम्यम गृह्यते तदा किं भविष्यति? सकारस्य स्थाने मूर्धन्यः ठकारः अपि प्राप्स्यति। अतः उभयोः ऋकारस्य ठकारस्य च वारणाय अस्माभिः बाह्य प्रयत्न कृतम अंतरतम्यम अपि ग्राह्यम्, आभ्यंतर प्रयत्न कृतम अंतरतम्यम अपि ग्राह्यम्। यस्य आदेशेषु मध्ये यस्य वर्णस्य बाह्याः प्रयत्नाः विवारश्वासाघोष महाप्राणाः अपि सन्ति, यस्य च आभ्यंतर प्रयत्नः ईषद् विवृतम् अपि अस्ति, स एव वर्णः सकारस्य स्थाने मूर्धन्यः आदेशः भविष्यति। तादृशः वर्णः कः अस्ति? षकारः एक एव। यतोहि तस्य ईषद् विवृतम् आभ्यंतर प्रयत्नः अपि अस्ति, विवारश्वासाघोष महाप्राणाः बाह्याः प्रयत्नाः अपि सन्ति। ऋकारस्य ईषद् विवृतम् आभ्यंतर प्रयत्नस्तु अस्ति, किन्तु बाह्य प्रयत्नाः विवारश्वासाघोषादयः न सन्ति। ठकारस्य विवारश्वासाघोषादयः बाह्य प्रयत्नाः सन्ति, किन्तु ईषद् विवृतम् आभ्यंतर प्रयत्नो नास्ति। अतः उक्तं तत्र स्मरन्तु आदेश प्रत्यययोः इति सूत्र व्याख्यायां रामेषु इत्यत्र सुपः सकारस्य स्थाने मूर्धन्यादेशे कर्तव्ये कः मूर्धन्यः भवति इति सिद्धांत कौमुद्याः मूले पंक्तौ लिखितम् अस्ति। किं लिखितम् अस्ति? विवृतस्य अघोषस्य सस्य तादृशः एव शः। विवृतस्य आभ्यंतर प्रयत्नवतः अघोषस्य अघोषोपलक्षिताः सर्वे बाह्य प्रयत्नाः विवारश्वासाघोष महाप्राणाः अघोषादि बाह्य प्रयत्नवतश्च सकारस्य स्थानिनः प्रसंगे मूर्धन्यः षकारः तादृशः एव भवति। मूले लिखितम् अस्ति तत्र आदेश प्रत्ययो इति सूत्रे द्रष्टव्यं भवद्भिः। साइव प्रक्रिया अत्रापि वर्तते। शैव मूर्धन्यादेशः अस्ति, एकमेव पदम् अस्ति, अपदान्तस्य मूर्धन्यः इति सूत्रात् तदेव अनुवृत्तम् अस्ति। आदेश प्रत्ययो इत्यत्रापि तदेव अनुवृत्तम् अस्ति, उपसर्गात् शृणोति इत्यत्रापि। अतः आभ्यंतर प्रयत्न बाह्य प्रयत्न कृत साम्यं गृहीत्वा दन्त्यस्य सकारस्य स्थाने मूर्धन्यः मूर्धन्य षकारः भवति आदेशः। अस्य सूत्रस्य अर्थः स्पष्टतया अवगतः। उपसर्गात् अर्थात् उपसर्गस्थात् निमित्तात् इन रूपात् परेषां सुनोत्यादीनां धातूनां यः आदिः अवयवः सकारः आदेश रूपः एकत्र आदेश रूपः नास्ति। सेनय इत्यत्र सेनय इति नाम धातुः वर्तते, तत्र सकारः आदेश रूपः नास्ति। अन्यत्र सर्वेषु धातुषु आदेश रूपः सकारः अस्ति। तस्य सकारस्य स्थाने मूर्धन्यादेशः षकारो भवति। रूपं यत् प्रदत्तम् अस्ति उदाहरणं निषेधति इति, तस्य सिद्धेः प्राक्
सुनोत्यादीनां विषये अस्माभिः चर्चा विधातव्या। सुनोति इति शब्दस्य कः अर्थः, सुबति इत्यस्य कः अर्थः ज्ञातव्यम्। अग्रे सौविध्यं भविष्यति, विचारे स्पष्टता आयास्यति। सुनोति हि इत्यस्य कः अर्थः? सुनोति इति श्नु विकरणः सु धातुः निर्दिष्टः अस्ति। किमर्थं श्नु विकरणस्य निर्देशः अस्ति? अन्य विकरण विशिष्टस्य निवारणाय। शु धातुः श्नु विकरणः अपि अस्ति, श्नु भिन्न विकरणः अपि अस्ति। श्नु विकरणस्तु भवति स्वादि प्रकरणे, स्वादेः प्रथमः धातुः एव शु धातुः वर्तते, श्रूय अभिशवे सुनोति। अस्यैव धातोः नाम्ना गणस्य नामकरणं कृतम् अस्ति स्वादिः इति। स्वादिगण पठितः श्नु विकरणः यः शून्य अभिशवे इति धातुः अस्ति, तस्यैव धातोः ग्रहणम् अत्र अस्ति षत्वार्थम्। उपसर्गस्थात् निमित्तात् परस्य श्नु विकरणस्यैव सु धातोः सकारस्य षत्वं भवति। अन्ये ये सु धातवः सन्ति तेषां सकारस्य षत्वं न भवति। अन्यः कः अस्ति सु धातुः? अन्यः अस्ति भुवादिगण पठितः सु प्रसवैश्वर्ययोः इति धातुः, यस्य रूपं भवति सवति। शपि परे सु धातुः उकारस्य गुणे अवादेशे सवति इति रूपं भवति। तस्य ग्रहणम् अत्र नास्ति। बहुवादिकस्य सु धातुः सकारस्य षत्वम् अनेन सूत्रेण न क्रियते, स्मरणीयम्। किंच अदादौ अपि शु प्रश्वैश्वर्ययोः इति धातुः वर्तते। अतः अयं सु धातुः लुग् विकरणः अपि अस्ति, शप विकरणः अपि अस्ति, लुग् विकरणः अपि अस्ति। अदादौ रूपं भवति सौति। अनयोः धातोः ग्रहणं नास्ति। अतः उपसर्गात् परत्वे सत्यपि अनयोः धातोः प्रयोगे सकारस्य षत्वं न भवति। अभिसवति, परिसवति, अनुसवति, अभिसौति, परिसौति, अधिसौति, येषु सत्वं सकारस्य षत्वं मूर्धन्यादेशो न भवति। कुत्र भवति? श्नु विकरणस्यैव सु धातोः। अभिशृणोति, अभिशृणोति, सुनोति इत्यत्र अभि इति उपसर्ग योगे, अभि इति उपसर्गे निमित्तम् अस्ति इण्, तस्मात् परस्य सुनोतेः सकारस्य मूर्धन्यादेशो भवति। सकारस्य मूर्धन्ये कृते तस्मात् परस्य नकारस्य अट्कुवाङ् इति णत्वं भवति। णत्वे कृते रूपं जायते अभिशृणोति इति। तथैव अन्येषु अपि लकारेषु लुटि अभिश्रोता, लृटि अभिशोष्यति, एवं एवं कृदन्तेषु प्रयोगेषु अपि अभिश्रोता, अभिशावकः, एवं प्रकारेण रूपाणि भवन्ति। यत्र यत्र इण् विशिष्टात् उपसर्गात् परः सुनोतेः सकारः लभ्यते, तत्र तत्र तस्य सकारस्य मूर्धन्यादेशो भवति। किन्तु बहुवादिकस्य सु धातोः आदादिकस्य सु धातोः न भवति इति सुनोति शब्द व्याख्या संजाता। एवमेव अन्येषाम् अपि व्याख्या अग्रिमे पाठे अस्माभिः विधास्यते श्वः। सुवति इत्यादीनाम्। अद्य अत्रैव पाठः तिष्ठतु। ओम शांति शांति शांति।